येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्सनं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अदसोमादिति सूत्रं पंचमे अध्याये किं पंचमे आह्निके एतदिदानीं द्वितीयं सूत्रम् आहत्य तु द्वादशं सूत्रम् अष्टाध्याय्याम्। प्रथमतया एव अस्माभिः सिद्धान्तकौमुद्यां यथा अर्थः दृष्टः तथा अर्थः प्रापणीयः इत्येव भाष्यकाराः किञ्चित् प्रयासं कुर्वन्ति। अत्र अस्माभिः पठनकाले दृष्टम् ईदूदे द्विवचनं प्ररह्यम् इति सूत्रेण अत्र प्ररह्यसंज्ञा न प्राप्नोति, असिद्धमस्ति। अत्र ईत्वम् ऊत्वं यद्विधीयते तदसिद्धमस्ति, यतो हि तद्विधायकं सूत्रं त्रिपाद्यां वर्तते इति अयं विषयः अस्माभिः दृष्टः। ततः परं पुनः पृष्टं तर्हि अदसोसेर्दादुदोमः इत्यनेन विधीयमानस्य ईत्वस्य मत्वस्य च त्रिपाद्यां वर्तमानत्वेन असिद्धत्वं भवति चेत् कथम् अदसोमादित्यनेनापि वक्तुं शक्यते प्रगृह्य संज्ञा इति पुनः प्रश्नः प्राप्तः एव। तस्मिन् प्रश्ने प्राप्ते अस्माभिः कौमुद्यनुसारेण मात् इति ग्रहणसामर्थ्यात् अदसोमात् इत्यत्र मात् इति ग्रहणसामर्थ्यात् सिद्धत्वं भवति मत्वस्य ऊत्वस्य च इत्यंशः स्वीकृतः। आश्रयात् सिद्धो भवति तस्मात् इष्टसिद्धिर्भवति इति सिद्धान्तकौमुद्यां सिद्धान्तभूतः अंशः यः प्रतिपादितः सः अस्माभिर्दृष्टः। अपेक्षितं चेत् एकदा वृत्तिं दृष्ट्वा आगच्छामः। अस्मात् परौ ईदूतौ, अस्मात् इत्युक्ते अत्र अधशब्दः यः उपात्तः तस्मात् अधशब्दात् परौ यौ ईदूतौ ईकार ऊकारौ तौ प्रगृह्यौ स्तः। एकारस्य किमर्थं नास्ति भोः? ईदूदे द्विवचनं प्रगृह्यमित्यतः एदित्यपि खलु अनुवर्तते इति प्रश्ने तत्तु अत्र उक्तम्। माद्ग्रहणे एकारोऽप्यनुवर्तेत इति अत्र अस्ति, असति माद्ग्रहणे इति। तर्हि माद्ग्रहणं यदि न क्रियेत तर्हि एत् इत्यपि अनुवर्तेत। माद्ग्रहणं कृतमस्ति इति कृत्वा एत् इति नानुवर्तते। किमर्थं भोः माद्ग्रहणं कृतम् इत्यनेन एकारः कुतः नानुवर्तते? कः सम्बन्धः इति चेत् मकारस्य अग्रे कदापि अधशब्दे एकारः न वर्तते, तस्मात् सः अत्र प्रयोजनाभावात् नानुवर्तते। यतः वयमपि कुत्रचित् किमपि कार्यार्थं गन्तव्यम् इति आज्ञा आयाति चेत् वयं तदा पृच्छामः किं प्रयोजनं कृत्वा किं साध्यम्, एतस्य किं प्रयोजनमिति। तद्वदत्र एकारः अपि अनुवृत्तिकाले पश्यति, मकारादग्रे अधशब्दे एकारस्य सम्भवः नास्ति, अतः तद् नानुवर्तते इति। अतः अत्र किं स्वीकृतम्? ईदूतौ इत्येव व्याख्यानं कृतम्। अस्मात् परौ ईदूतौ प्रगृह्यो स्तः अमी ईशाः। अत्र द्विवचनम् एकवचनं बहुवचनम् इत्यादि कोऽपि विचाराः न वर्तन्ते। ईदूत् प्रगृह्यम् इति केवलम् अनुवर्तते। ईदूत् प्रगृह्यम् द्विवचनमिति नानुवर्तते। यदि द्विवचने एव इष्टं स्यात् तर्हि एतस्य सूत्रस्य अपेक्षा एव न भवति स्म पुनः। तदानीम् उभयोः सूत्रयोः समानार्थता भवति स्म। किंच एतत् सूत्रं तदर्थमपि अपेक्षितं यतो हि ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रदृष्ट्या ईत्वम् ऊत्वं मत्वम् एतत् सर्वम् असिद्धमस्ति। यतो हि ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं बहुत्र चरितार्थं। हरि एतौ गंगे अमु बहुत्र चरितार्थं तत्। तस्य कृते अधशब्दः एव अपेक्षितः इति नास्ति, तस्य चरितार्थता अस्ति। तर्हि सति प्रयोजने सूत्रं पुनः न पश्यति किं मया कर्तव्यं किं मना कर्तव्यम् इति आकांक्षा तस्य न उदेति। परन्तु
अधसोमादिति सूत्रस्य कृते तु किमपि प्रयोजनं न उक्तं, यतोहि अधशब्दादग्रे ईदूतो भवतः चेत् प्रगृह्यसंज्ञा भवति इति उच्यते। तर्हि अधस्य शब्दे कुत्र अस्ति ईकारो वा उकारो वा? न वर्तते, स्वतः तु न वर्तते, प्रक्रियया एव साध्यः। सा च प्रक्रिया कथं भवति? त्रिपाद्यां वर्तमानेन सूत्रेण भवति। तच्च त्रिपादीस्थं सूत्रं यदि असिद्धं तर्हि इदं सूत्रमेव व्यर्थं भवति। अतः सूत्रं व्यर्थं न भवेत् इत्येतदर्थं मकार विधानम उकार इकार विधानं च सिद्धं भवति इत्यर्थं स्वीकृत्य उदाहरणानि स्पष्टीकृतानि अमी ईशाः रामकृष्णावमो आसाते इति। एतद्वयमपि द्विवचनस्यैव। अत्र उदाहरणानि पूर्वं मया दर्शितान्यपि द्विवचनस्यैव, परन्तु ईकारस्य अमी इत्यादि रूपाणि बहुवचनेपि सन्ति। जस्सि जस् प्रत्ययेपि तानि रूपाणि वर्तन्ते। किम् ईकारः बहुवचने ईत्वं विधीयते, अतः तान्यपि रूपाणि वर्तन्ते। अतः तेष्वपि प्रगृह्य संज्ञा भवेदित्येतदर्थं पुनरेतत् सूत्रम् आरब्धम् इति सामान्यतया अस्माभिर्दृष्टम्। भाष्यकारः किं चिन्तयति? भाष्यकारस्य क्रमः कश्चित् भवति, तदस्माभिः ज्ञायते एव। सः क्रमं त्यक्त्वा कुत्रापि न गच्छति, एकस्यानन्तरम् एकम् एकस्यानन्तरम् एकम् एवं घट्टरूपेण गच्छति। तर्हि तस्य प्रथमतया विचारः कः? विचारः मूत्वं मीत्वं। मूत्वं मीत्वम् इत्यस्य कः अर्थः? ईत्वम् ऊत्वं मत्वञ्च इति कार्यत्रयम्। ईत्वम् ऊत्वं मत्वम्, एतत् सर्वं योजयित्वा किं वदामः? मीत्वं मूत्वम् इति वदामः। यतोहि मकारः भवति ईत्वं भवति चेत् मी इति रूपं भवति, मकारः भवति ऊत्वं भवति चेत् मू इति रूपं भवति। तदतः वयं वदामः मीत्वं मूत्वम् इति। अतः प्रथमतया एव सः विचारः आरभ्यते, मीत्वं मूत्वं यद् विधीयते केन सूत्रेण? अदसोसेर् दादुदोमः इत्यनेन सूत्रेण, एवमेव अनन्तरम् ईच बहुवचने तेनापि सूत्रेण यद् विधीयते तयोः द्वयोः अपि त्रिपाद्यां वर्तमानत्वेन असिद्धत्वमस्ति। असिद्धत्वात् प्रगृह्य संज्ञा न प्राप्नोति इति एवं विषयः अत्र आरभ्यते। अतः सिद्धान्तकौमुद्यां तु निर्णयः उक्तः, सः इदानीं पार्श्वे स्थापनीयः। सः निर्णयः कथं प्राप्यते इति अत्र भाष्ये ज्ञातुं शक्नुमः। तर्हि मूत्वमीत्वयोः असिद्धत्वनिराकरण अधिकरणम्। तर्हि मूत्वं मीत्वं च असिद्धं न भवति इति अनेन अधिकरणेन प्रतिपाद्यमानः विषयः। कथं प्रतिपाद्यते? तत्र वार्तिकम् मात् प्रगृह्य संज्ञायां तस्या सिद्धत्वात् अयावेकादेश प्रतिषेधः इति प्रथमं वार्तिकम्। भवन्तः एतत् किञ्चित् अस्मिन् पुस्तके सुलभतया अवगन्तुं शक्नुवन्ति। यत्र एवं बृहत् पुष्पं भवति, एवं पुष्पचिह्नं भवति, तद् वार्तिकमिति परिगण्यते। यत्र पुष्पं न भवति, केवलं डिज़ैन् भवति, चिह्नवद् भवति, तद् भाष्यम् इति अवगन्तव्यं। यतो अत्र अधः भाष्यभागः अस्ति, तस्मिन् भाष्यभागे चिह्नं नास्ति, परन्तु तद् भाष्यं। परन्तु एवमेव क्वचित् लिखितं भवति किं बृहदक्षरैः, तत्परन्तु सर्वं वार्तिकम् एव इति कोऽपि नियमः नास्ति। कदाचित् भाष्यस्यैव पङ्क्तिः तथा लिखिता भवति, तस्य कृते उच्यते भाष्यवार्तिकम् इति। अत्र वर्तमानमेतत् वार्तिककारवार्तिकम्, अधः वर्तमानं भाष्यं वार्तिकस्य व्याख्यानभूतं भाष्यम्। इतोपि कदाचित् सन्दर्भेषु भाष्यवार्तिकान्यपि वर्तन्ते, अहम् अन्यस्मिन् काले तदर्शयिष्यामि। मात् प्रगृह्य संज्ञायां तस्या सिद्धत्वात् अयावेकादेश प्रतिषेधः वक्तव्यः इति दोषः। एषः वक्तव्यः भवति इति दोषः। किं वदन्नस्ति वार्तिककारः इति भाष्यकारः विवरणं करोति। मात् प्रगृह्य संज्ञायां तस्य, तस्य इत्युक्ते मात् प्रगृह्य संज्ञायां तस्य इत्युक्तं। तस्य इति सर्वनामपदं। सर्वनामपदस्य कः अर्थः? प्रक्रांत प्रधानम अर्थः।
तर्हि सर्वनाम्नः लक्षणमस्ति प्रक्रान्तप्रधानपरामर्शकत्वम् इति। लिखित्वा रक्षन्तु। प्रक्रान्तप्रधानपरामर्शकत्वं सर्वनाम्नां स्वभावः सः। यथा रामः देवालयं गच्छति, सः तत्र भजनं करोति इति वदामः। तर्हि रामः देवालयं गच्छति, सः तत्र इत्यत्र सः इति पदेन किं मया स्वीकर्तव्यम् इति प्रश्ने पूर्वस्मिन् वाक्ये प्रधानः कः? रामः, यतोहि सः कर्ता, सः प्रधानः। अग्रे सः इति पदेनापि देवालयः न स्वीकर्तव्यः। सः देवालयः उपविशति भजनं करोति इति न, सः रामः भजनं करोति इति। एवं रूपेण प्रक्रान्तप्रधानपरामर्शकत्वं सर्वनाम्नां स्वभावः। एवमेव अत्र इदानीं मात् प्रगृह्यसंज्ञायां तस्य असिद्धत्वादित्यस्ति। तस्य इत्यनेन किं ग्रहणीयम् इति प्रश्ने तस्य ईत्वस्य ऊत्वस्य च इति लिखितं भाष्यकारैः। मात् प्रगृह्यसंज्ञायां तस्य इत्युक्ते मकारेण सह विधीयमान ईत्व ऊत्वस्य च। एतदेव तत्र अवतरणे लिखितं पक्किकायां मूत्वमीत्वमिति। मकारेण सह विधीयमान ईत्व ऊत्वयोः असिद्धत्वात्। असिद्धत्वम् इत्युक्ते ज्ञान अभावः, तदस्ति इति न ज्ञायते। तर्हि प्रक्रियादशायाम् अत्र पश्यन्तु, अत्र अवगम्यते। अत्र इदानीम् एतन्नास्ति इति चिन्त्यताम्। एतद् नास्ति, एदं सूत्रमस्ति, एतत् किमपि कार्यं भवति इति ज्ञानं न जायते चेत् किं रूपम् इति चिन्तयति? आदौ इति रूपं चिन्तयति। तर्हि आदौ आसाते इति रूपमस्ति इति चिन्त्यताम्। आदौ आसाते इत्येव सूत्राणि चिन्तयन्ति। वस्तुस्थित्या किं रूपमस्ति? अमू आसाते इति रूपमस्ति, परन्तु अन्यानि सूत्राणि किं चिन्तयन्ति? आदौ आसाते इत्यस्ति इति चिन्तयन्ति। किमर्थम्? अदसोसेर्दादुदोमः इत्यनेन यत् क्रियते मत्वम् ऊत्वञ्च तत् अन्येषां सूत्राणां कृते न ज्ञायते। अत्र किं का सन्धिः प्राप्नोति? प्रथमे उदाहरणे वदन्तु तर्हि पश्यामः। अत्र अमी अत्र इति वर्तते। अमी अत्र इति असौ अमू अमी इति रूपम्। अमी इत्यत्र रूपसिद्धो कथं भवति? अदे इति रूपं भवति आदौ। अदे इत्यवस्थायाम् अदसोसेर्दादुदोमः इति अनुवर्तमाने एत ईद् बहुवचने इति सूत्रेण एकारस्य ईकारादेशः, तेन सह दकारस्य मकारादेशः। किं रूपं जातम्? अमी इति रूपं जातं। परन्तु एतद् रूपं कृतमिति अन्यानि सूत्राणि न जानन्ति। तर्हि किं चिन्तयन्ति ते? अत्र अदे इत्येव रूपमस्ति इति चिन्तयन्ति। तर्हि अदे अत्र इत्यवस्थायां का सन्धिः कर्तव्या अस्माभिः? एचोयवायावः इत्यनेन ऐ इत्यादेशः कर्तव्यः। एकारस्य अचिपरतः अयादेशः। अतः सूत्रं तु चिन्तयति, एचोयवायावः इति सूत्रं चिन्तयति, अत्र अदे अत्र इति वर्तते, अतः अहं गत्वा एचोयवायावः इत्यनेन अयादेशः करिष्यते मया इति तत् चिन्तयति। परन्तु किमस्ति? अमी अत्र इति अस्ति, तत् न ज्ञायते। परन्तु एवमेव द्वितीयमस्ति अमी आसाते इति। आसाते इति द्विवचनं। तर्हि अमी इत्यपि द्विवचनम्। अमी अत्र इति बहुवचनस्य उदाहरणम्, अमी आसाते इति द्विवचनस्य उदाहरणम्। अमी आसाते इत्यत्र किं रूपमस्ति? अन्येषां सूत्राणां दृष्ट्या तत्र किं रूपमस्ति इत्युक्ते आदौ इति रूपमस्ति। यथा अत्र पश्यन्तु, अस्माभिः अत्र रूपसिद्धिर्द्रष्टुं शक्यते। आदौ इति रूपमस्ति। तद् आदौ इत्यस्ति इति चिन्तयन्ति अन्यानि सर्वाणि सूत्राणि। अतः आदौ इत्यस्ति इति कृत्वा आदौ आसाते इत्यत्र यथा अदावासाते इति एचोयवायावः भवितुमर्हति, तद्वत् अमी आसाते इत्यत्रापि अत्र मीत्वं मत्वं च न ज्ञायते इति कृत्वा सन्धिः अयादेशरूपम् अत्र प्रवर्तेत इति दोषः। एवमेव अमू अत्र इति अस्ति।
अमू इत्यपि द्विवचनं तत्र कथं भवति अमू अत्र इत्यवस्थायाम् अत्र रूपं दत्तमस्ति पश्यन्तु रूपसिद्धिः अत्र कृता अस्ति अदे इति पूर्वस्थितिर्भवति अत्र एतद् असिद्धम् आदसोसेर्दादुदोमः इति न ज्ञायते तर्हि रूपं किमस्ति अदे इति अस्ति अदे अत्र इत्यवस्थायां किं भवेत् पुनः एचोयवायावः इत्येव प्रवर्तेत एवमेव अमू आसाते इत्यत्रापि एवमेव स्यात् अत्र पश्यन्तु अमू आसाते इत्यत्रापि एवमेव स्यात् अदे इत्यस्ति इति कृत्वा अयादेशादिप्रसङ्गः इति वदन् अस्ति अतः तस्य प्रतिषेधो वक्तव्यः तेषां प्रतिषेधः वक्तव्यः इति एकः क्लेशः भवति किमर्थम् अयं क्लेशः भोः प्रगृह्यसंज्ञा उक्ता अस्ति तर्हि प्रकृतिभावः भविष्यति सत्यं वा प्रगृह्यसंज्ञा उक्ता अस्ति अदसोमादिति सूत्रेण अतः प्रकृतिभावः भविष्यति तस्मात् सन्धिः नैव भवति अतः एते दोषाः न सन्ति खलु इति वक्तुं न शक्नुमः किमर्थं वक्तुं न शक्नुमः अदसोमादिति सूत्रमपि कुत्र अस्ति प्रथमे अध्याये सपादसप्ताध्याय्याम् अस्ति तर्हि अदसोमादिति सूत्रस्य दृष्ट्यापि किं न ज्ञायते अत्र ईत्वम् ऊत्वं जातमस्ति इति न ज्ञायते न ज्ञायते चेत् तत् प्रगृह्यसंज्ञां कर्तुं शक्नोति वा प्रगृह्यसंज्ञां कर्तुं न शक्नोति कर्तुम् इच्छति चेदपि अमू इति भवनोत्तरं तत् कर्तुम् इच्छति पश्यन्तु कथं स्थितिरस्ति अदे इति वर्तते अथवा अदौ इति वर्तते इत्यवस्थायाम् अदसोमादित्यनेन प्रगृह्यसंज्ञा कर्तुं न शक्यते किमर्थं न शक्यते आदौ इत्यत्र ऊकारः नास्ति मकारोऽपि नास्ति आदे इत्यत्र ईकारः नास्ति मकारोऽपि नास्ति अतः अनेन सूत्रेण तु कस्य क्रियते प्रगृह्यसंज्ञा आदसः परस्य ईकार ऊकारस्य प्रगृह्यसंज्ञा क्रियते तत्तु अत्र न वर्तते अतः आदौ इत्यवस्थायां प्रगृह्यसंज्ञा न प्राप्नोति तर्हि तत्र कार्यद्वयं प्राप्यते आदौ इत्यवस्थायाम् अदसोसेर्दादुदोमः इत्यनेन मत्वं करणीयं वा अथवा एचोयवायावः इत्यनेन अयादेशः कर्तव्यो वा इति तच्चिन्तयति अयादेशस्य कृते तु अत्र मुत्वं भवति वा न भवति वा इति ज्ञानमेव नास्ति यतोहि असिद्धं त्रिपाद्यां वर्तते अतः किं करोति स्वयमागत्य डैरेक्ट् आदौ कार्यं कृत्वा स्थापयति किं करोति अयादेशं करित् अयादेशः क्रियते चेत् आदयत्र इति जातम् अदे अत्र इत्यासीत् अदयु अत्र इति जातम् तर्हि अदयत्र इत्यवस्थायां भवतु इदानीम् अदसोसेर्दादुदोमः इति मत्वमूत्वं च कुर्मः इति यदि कुर्मः तर्हि द इत्यत्र दकारस्य मकारः तस्य अग्रे वर्तमानस्य अकारस्य उकारः भूत्वा किं रूपं प्राप्नोति अमुयत्र इति रूपं प्राप्नोति अमुयत्र इति रूपं प्राप्नोति इष्टं रूपं किम् अमी अत्र इति रूपम् इष्टं सत्यं वा अमी अत्र इति रूपम् इष्टं प्राप्नोति रूपं किम् अमुयत्र ह्रस्व उकारः दीर्घोऽपि न अमुयत्र इति रूपं प्राप्नोति इति एवं दोषः प्रसज्यते अतः तस्य दोषस्य निराकरणार्थं भवता एवं सूत्रं कर्तुमेव न शक्यते अदसोमादिति सूत्रं करोति चेत् एतदिष्टं सिद्धं न भवति इति वदन् अस्ति किमर्थम् इष्टं सिद्धं न भवति इति इतोपि किञ्चित् चिन्तनीयं सूत्रं कदा प्रगृह्यसंज्ञां करोति यदा मत्वं भवति यदा ईत्वमूत्वौ च भवतः मकारानन्तरम् ईत्वमूत्वौ यदि भवतः तर्ह्येव इदं सूत्रं किं करोति प्रगृह्यसंज्ञां करोति तदानीमेव अयं दोषः यतोहि मत्व आगमनपर्यन्तमपि प्रगृह्यसंज्ञा दातुं न शक्यते
यावत्पर्यन्तं मत्वन्न भवति अधसोसेर्दादुदोमः इति यावत्पर्यन्तं कार्यं न करोति तावत्पर्यन्तम् अधसोमादिति किमपि कर्तुमेव न शक्नोति तूष्णीम् उपविशेत् इति कृत्वा अयं दोषः। यदि तु अस्माभिः अधसः प्ररिह्य संज्ञा भवति इत्येव उक्तं स्यात् ईदूदेदित्यपि नानुवर्तते मादित्यपि नास्ति केवलं सूत्रं किम् अधसः इति सूत्रं। कः अर्थः अधशब्दस्य प्ररिह्य संज्ञा भवति इत्यर्थः। तर्हि अधशब्दस्य प्ररिह्य संज्ञा भवति तदा अमी वा भवतु अमु वा भवतु अधः इति वा भवतु कथञ्चित् भवतु अधशब्दस्य प्ररिह्य संज्ञा भवति तर्हि इष्टं सिद्ध्यति अमु अत्र अमी अत्र इति इष्टं सिद्ध्यति अत्र प्ररिह्य संज्ञा प्राप्नोति परन्तु यत्र नापेक्षितं तत्रापि प्राप्नोति इति दोषः अस्ति। यत्र प्ररिह्य संज्ञा नैवापेक्षिता तत्रापि प्राप्नोति इति दोषः भवति। अतः भासूत्रकारेण किं कृतम् अधसोमात् इति कृतम् अधसः इति न कृतम्। परन्तु अधसोमादिति क्रियते चेत् पुनः दोषः खलु इति दोषः आशङ्क्यते। अत्र भवन्तः कैयटे कुत्र कुत्र किं किं प्राप्यते इति एतावत्पर्यन्तम् अन्तिमपङ्क्तित्रयं त्यजन्तु तस्मात् प्राक् एतावान् भागः यः अस्ति तत्र तत्सर्वं लिखितमस्ति द्रष्टुमर्हन्ति। अग्रे तर्हि प्ररिह्यसंज्ञायां दोषः भवति इति दोषस्तु प्राप्तः। मात् प्रवृत्तिसंज्ञायां तस्य ईत्वस्य ऊत्वस्य च सिद्धत्वात् अयावेकादेशाः प्राप्नुवन्ति तेषां प्रतिषेधो वक्तव्यः। अमी अत्र अमी आसाते अमु अत्र अमु आसाते इत्येतेषु दोषः प्राप्नोति इत्युक्तम्। ततः परं किं वदति तस्य दोषः नास्ति इति कश्चन आशङ्कां करोति। भोः भवान् यद् दोषं वदति सः दोषः एव नास्ति खलु कः दोषः नास्ति कथं दोषः नास्ति सः वदति ननु च प्ररिह्य संज्ञा वचनसामर्थ्यादयादयो न भविष्यन्ति। तदेव अस्माभिः प्रथमं यद्दृष्टं प्ररिह्य संज्ञा विधीयते प्ररिह्य संज्ञा विधीयते तदानीमपि भवान् प्रकृतिभावं त्यक्त्वा सन्धिमेव यदि करोति पश्यन्तु प्रकृतिभावः किमर्थः सन्धेः अभावसाधनार्थः सन्धिः न भवेत् इति वक्तुं प्रकृतिभावार्थं प्रगृह्य संज्ञा विधीयते। भवान् तु प्रगृह्य संज्ञा अस्ति चेदपि पुनः सन्धिं यदि करोति तर्हि प्रगृह्य संज्ञा किमर्थं दातव्या तस्य किं प्रयोजनं सत्यं वा कश्चित् पुरुषः भोजनार्थं गृहमाहूतः परन्तु पाक एव न क्रियते चेत् प्रयोजनं नास्ति खलु आह्वानस्य सः भोजनार्थमेव आहूतः परन्तु भवद्भिः भोजनमेव निर्मितं तद्वद् भविष्यति। प्रकृत्य संज्ञा दत्ता प्रकृतिभावः भवेदिति परन्तु भवन्तः प्रकृतिभावं न कुर्वन्ति सन्धिं कुर्वन्ति चेत् प्रकृत्य संज्ञायाः किं फलम्। अतः प्रकृत्य संज्ञा विहिता अस्ति तस्मात् प्रकृतिभावः भविष्यति सिद्धं वा असिद्धं वा किं वा भवतु प्रकृतिभावः भविष्यति किमर्थं प्रकृत्य संज्ञा विहिता अस्ति। तदेव वदन् अस्ति पूर्वपक्षी ननु च प्रकृत्य संज्ञा वचन सामर्थ्यादयादयो न भविष्यन्ति इति पूर्वपक्षी पृच्छति। तस्मात् अधसोमादिति सूत्रं सम्यगेव इष्टं सिद्धं चेत् तत्र पुनः भाष्यकारः वदति किम् पश्यन्तु तत्र एकं पुनर्वार्तिकम् आरब्धम् वचनार्थो हि सिद्धे किं वचनार्थो हि सिद्धे पश्यन्तु केवलं वार्तिकं पश्यामश्चेत् नावगम्यते। अत्र पश्यन्तु स्पष्टं ज्ञायते वा अत्र अहं दर्शयामि भेदम् अत्रैव भाष्यवार्तिकं कथं भवति वार्तिककारस्य वार्तिकं कथं लिखितं भवति। पश्यन्तु एतद् वार्तिककारस्य वार्तिकम् अत्र यत् पुष्पचिह्नमस्ति तस्य मध्ये कश्चन भागः वर्तते त्यक्तभागः वर्तते स्पेस् वर्तते एतद् भाष्यकारस्य वार्तिकं भाष्यकारस्य वार्तिकस्य चिह्नं कथं कुर्वन्ति इति पश्यन्तु एवम् अत्र मध्ये रन्ध्रं नास्ति सुन्दरचित्रमपि नास्ति एतत् किञ्चित् सुन्दरचित्रमस्ति तस्मात् पुष्पे भेदः दर्श्यते
हा तर्हि अस्माभिः भाष्यलक्षणं पूर्वं चिन्तितमासीत्। स्वपदानि च वर्ण्यन्ते इति तत्र दलमस्ति। तर्हि एतत् स्वपदम्, एतत् भाष्यकारस्यैव पदं। वचनार्थो हि सिद्धे इति भाष्यकारस्यैव वाक्यं। तस्यैव वाक्यस्य व्याख्यानम् अधः एतावद्भिः पङ्क्तिभिः करोति भाष्यकारः। आक्षेपसाधकं भाष्यवार्तिकं। कः आक्षेपः? पूर्वम् आक्षेपः कः प्राप्तः? सूत्रमस्ति चेदपि दोषः भवति इति आक्षेपः प्राप्तः। तदुपरि पुनः आशंका कृता नास्ति, वचनात् भविष्यति इति पुनः पूर्वपक्षी पृष्टवान्। तस्य निरासं कृत्वा अस्माभिः पृष्टः यः आक्षेपः, सूत्रमस्ति चेदपि दोषः भवति इति यः क्लेशः अस्माभिरुद्भावितः, तस्य पुनः साधनं करोति। सः दोषः तथैव अस्ति, न निराकर्तुं शक्यः इति। नेदं वचनाल्लभ्यं। पूर्वपक्षिणा किमुक्तं? वचनार्थ भविष्यति इत्युक्तं। पश्यन्तु, ननु च प्ररह्यसंज्ञा सामर्थ्यादयादयो न भविष्यन्ति इति। तर्हि प्ररह्यसंज्ञा वचनसामर्थ्यात् अयादयः न भवन्ति इति पूर्वपक्षी पृच्छति। परन्तु किं वदति भाष्यकारः? वचनस्य अन्यत् किञ्चित् प्रयोजनमस्ति, अतः वचनात् भविष्यति इति वक्तुं न शक्नुमः। किं तत् प्रयोजनं वचनस्य? नैदं वचनाल्लभ्यम् अस्ति हि अन्यदेतस्य वचने प्रयोजनं। किं प्रयोजनं भोः इति चेत् यच्छिद्धे प्ररह्यसंज्ञाकार्यं तदर्थमेतत् स्यात् अणोप्ररह्यस्यानुनासिकः इति। एतत् पूर्वमपि आगतम्। अणोप्ररह्यस्यानुनासिकः इति सूत्रम् अस्माभिर्ज्ञायते। कुत्र अस्ति अणोप्ररह्यस्यानुनासिकः इति सूत्रम्? अष्टमे अध्याये अस्ति, द्वितीये पादे वा तृतीये पादे। तर्हि बहु अन्ते वर्तते अणोप्ररह्यस्यानुनासिकः। तत्र इदानीम् अप्रगृह्यस्य इति प्रगृह्य निषेधार्थम् एतस्य प्ररह्यसंज्ञावचनस्य प्रयोजनमस्ति इति वदन् अस्ति। स्पष्टं शृण्वन्तु। अधसोमादिति सूत्रेण प्ररह्यसंज्ञा विधीयते, तस्य किमपि प्रयोजनम् अन्यद् नास्ति, अतः प्रकृतिभावः एव कर्तव्यः इति पूर्वपक्षिणा पृष्टम्। अस्माभिः किमुच्यते? अणोप्ररह्यस्यानुनासिकः इत्यत्र अप्रगृह्यस्य इति प्रतिषेधकोटौ अन्तर्भावार्थं प्ररह्यसंज्ञायाः प्रयोजनमस्ति। तर्हि अमी अत्र इत्यत्र अमी इति अनुनासिको न भवेत् इति अनुनासिक निराकरणमेव तस्य प्ररह्यसंज्ञायाः प्रयोजनम् इति किञ्चिदेकं प्रयोजनं लभ्यते। यदि लभ्यते एकं प्रयोजनं तर्हि सूत्रस्य सामर्थ्यं कल्पयितुं न शक्नुमः। यत्किमपि सूत्रं सामर्थ्यात् करोति इति वक्तव्यं चेत् तस्य सूत्रस्य किमपि अन्यत् कार्यं न भवेत्, तदानीमेव सामर्थ्यं वक्तुं शक्यते। परन्तु अत्र अधसोमादित्यनेन विधीयमानायाः प्रगृह्यसंज्ञायाः अमी अत्र अमू आसाते इत्यादौ अमी अमू इत्यनयोः अनुनासिकः न भवेत् इति अनुनासिक निषेधरूपं प्रयोजनमस्ति। तर्हि प्ररह्यसंज्ञायाः किं प्रयोजनम्? अनुनासिक निषेधः इति। तर्हि अनुनासिक निषेधः इति प्रयोजनमस्ति इति कृत्वा वचनात् प्ररह्यसंज्ञा विधान सामर्थ्यात् अत्र सन्धिर्न भवति इति वक्तुं न शक्नुमः इति प्रश्नः प्राप्तः। तस्मात् अमी अत्र अमू अत्र इत्यादो अयादयः प्राप्नुवन्त्येव इति दोषः पुनः स्थापितः। इदानीं प्रश्नः भवति, भोः प्ररह्यसंज्ञा सपासप्ताध्याय्यामस्ति, तस्मात् अयं क्लेशः। अणोप्ररह्यस्य अनुनासिकः इति कुत्र अस्ति तर्हि? तेन कथं ज्ञायते प्रगृह्यः इत्युक्ते अधसोतेर्दादुदोमः एत ईद् बहुवचने इत्यस्य सर्वस्यापि अपेक्षया अन्ते वर्तते अणोप्ररह्यस्य अनुनासिकः इति। तर्हि पूर्वत्र असिद्धमिति सूत्रेण किं क्रियते? इदं सूत्रं पूर्वत्र असिद्धमित्युच्यते, परम् असिद्धमिति नोच्यते।
अग्रे तु सिद्धं तस्मात् यथा टाकीस् मध्ये पृष्ठे उपविष्टस्य कृते पुरतः वर्तमानः ज्ञायते एव, पुरतः वर्तमानस्य कृते पृष्ठे कः अस्ति इति न ज्ञायते। एवमेव अणोप्ररह्यस्यानुनासिकः इति सूत्रस्य कृते अदसोसेर्दादुदोमः इति सूत्रं ज्ञायते। ज्ञायते इति कृत्वा तद्दृष्ट्या मीत्वं मूत्वं सर्वमस्ति। अतः तत्प्ररिह्यसंज्ञां स्वीकृत्य अनुनासिकनिषेधं प्रति प्ररिह्यसंज्ञायाः चरितार्थता अस्ति। अतः सिद्धे चारितार्थ्ये सामर्थ्यं कल्पयितुं न शक्यते। तदेव वदन्नस्ति यत् सिद्धे प्ररिह्यसंज्ञा कार्यं, यत् सिद्धे इत्युक्ते सिद्धे ईत्वे मीत्वे मूत्वे च सिद्धे प्ररिह्यसंज्ञायाः यत् कार्यं, किं कार्यम्, अणोप्ररिह्यस्यानुनासिकः इति अनुनासिकनिषेधरूपं कार्यं, तत्र प्ररिह्यसंज्ञाचरितार्थ, अतः सन्धिनिषेधार्थं तत् न प्रवर्तते इत्युक्तम्। तर्हि प्ररिह्यसंज्ञायाः एकमेव कार्यं जातं, किं, अनुनासिकनिषेधः इति। अणोप्ररह्यस्यानुनासिकः इति प्राप्यमाण अनुनासिकस्य निषेधः इति कस्य प्रयोजनम्, अदसोमादि प्ररिह्यसंज्ञायाः प्रयोजनम् इति। परन्तु एकः नियमः अस्ति। कः नियमः? नैकमुदाहरणं योगारम्भं प्रयोजयति इति नियमः। नैकं प्रयोजनं योगारम्भं प्रयोजयति। योगः इत्युक्ते योगासनमिति न अर्थः, अत्र योगः इत्यस्य सूत्रमित्यर्थः। नैकं प्रयोजनम्, एकमेव प्रयोजनमस्ति तत्साधनीयम् इति कृत्वा एतावत् बृहदेकं सूत्रं कर्तव्यं नास्ति। अतः सूत्रमेकं नूतनतया आरब्धव्यमित्युक्ते तस्य एकमेव प्रयोजनं न भवेत्, बहूनि प्रयोजनानि भवेयुः। अतः नैकम् उदाहरणं योगारम्भं प्रयोजयति। किमर्थम्? अत्र अनुनासिकनिषेधः प्रगृह्यसंज्ञया एव साधनीयः इति नास्ति, अन्यथा अपि साधयितुं शक्यः। कथं साध्यते? अणोप्ररह्यस्यानुनासिकः इति सूत्रम्। तत्र अधशब्दस्य प्ररिह्यसंज्ञा नास्ति चेत् अमू अमी इत्यादावपि अनुनासिकः प्राप्नोति इति दोषः प्राप्यते। परन्तु तस्य निराकरणं कथं कर्तुं शक्यते? एवं कर्तुं शक्यते, अणोप्ररह्यस्यानुनासिकः अदसो न इति सूत्रं कुर्मः। अणः अप्रगृह्यस्य अनुनासिकः भवति, अदसः न भवति। तर्हि अधशब्दस्य अनुनासिकः न भवति इति वक्तुम् अस्मिन्नेव सूत्रे अणोप्ररह्यस्यानुनासिकः इति अनुनासिकविधायके सूत्रे एव एकं पदं योजयामः। अणः अप्रगृह्यस्य इति कथनसन्दर्भे प्रगृह्येन सह अधशब्दमपि योजयामः, तेन इष्टसिद्धिर्भवति, अधसः अपि अनुनासिको न भवति इत्यर्थः सिद्ध्यति। तर्हि अदसः अनुनासिको न भवेदिति वक्तुं भवता प्रगृह्यसंज्ञा वक्तव्या इति किमपि प्रयोजनं नास्ति। पश्यन्तु, द्विविधं जातम् इदानीम्। अधशब्दस्य प्रगृह्यसंज्ञा उच्यते, अनन्तरं प्रगृह्यसंज्ञा कस्य अस्ति इति ज्ञातव्यं। प्रगृह्यसंज्ञां तत्र द्वारीकृत्य अनुनासिकनिषेधः वक्तव्यः। कथं भवति? प्रक्रिया किञ्चित् बृहती भवति, बुद्धो अधिकं चिन्तनीयं भवति। अप्रगृह्यस्य इत्यस्ति, प्रगृह्यसंज्ञा कस्य कस्य अस्ति इति ज्ञातव्यं, केन अस्ति इति ज्ञातव्यं, कदा अस्ति इति ज्ञातव्यं, तद् ज्ञात्वा अनुनासिकः न भवति इति निर्णयः कर्तव्यः इति किञ्चित् लाङ्ग् प्रोसेस्। तदपेक्षया अधशब्दस्य न भवति इत्युच्यताम्। इदानीं किमपि चिन्तनीयमस्ति वा? कदा न भवति, किं न भवति, किमपि नास्ति, अधशब्दस्य अनुनासिको न भवति, तावदेव। एतेन शिरसि भारः न्यूनः जातः, अल्पेन यासेन यत्नेन एतत् सर्वं सिद्धं भवति। अतः एकां प्रगृह्यसंज्ञां विधाय ततः परम् अनुनासिकनिषेधकरणापेक्षया अणोप्रगृह्यस्यानुनासिकः अदसो न, अदसः अपि अनुनासिको न भवति इति अनुनासिकस्यैव साक्षात् निषेधं कुर्वन्तु। किमर्थं? प्रगृह्यसंज्ञाम् उक्त्वा ततः परम् अनुनासिकनिषेधः वक्तव्यः, सः व्यर्थः।
अतः नैकम् उदाहरणं नैकं प्रयोजनं योगारंभं प्रयोजयति। योगारंभम् इत्युक्ते उत्सर्गसूत्रम् इति तत्र भवन्तः अपेक्षितं चेत् लिखित्वा स्थापयितुम् अर्हन्ति। योगारंभम् इत्युक्ते उत्सर्गसूत्रम् इत्यर्थः अत्र विवक्षितः। सर्वन्न इदानीं पश्यन्तु अग्नेर्ढक् इति सूत्रमस्ति। किं करोति एकमेव उदाहरणं करोति तत् आग्नेयः एकमेव रूपम् अन्यत् किमपि रूपं तेन न सिद्ध्यति। तर्हि एकम् उदाहरणं योगारम्भं न प्रयोजयति इति भवता एव उक्तं खलु इति चेत् तद् उत्सर्गसूत्रं नास्ति, तद् अपवादसूत्रमस्ति। एदन्तु उत्सर्गसूत्रमस्ति। अधसोमादिति उत्सर्गसूत्रमस्ति, संज्ञाविधायकं सूत्रमस्ति। तादृशं सूत्रं न आरब्धव्यम् इति। तस्मात् तादृशसूत्रारम्भज्ञापकात् सूत्रारम्भसामर्थ्यात् अवश्यं सन्ध्यादिकं बाधित्वा प्रकृतिभावः एव भवति इति। एतावता प्रथमाधिकरणे कश्चन भागः समाप्तः। अग्रिमं भागम् अग्रे पुनः द्रक्ष्यामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिः।